अथ शनैश्चरकृता नरसिंहस्तुतिः। श्रीकृष्ण उवाच सुलभो भक्तियुक्तानां दुर्दर्शो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुः भक्तैकवत्सलः। शनैश्चरस्तत्र नृसिंहदेवस्तुतिं चकारामलचित्तवृत्तिः। प्रणम्य साष्टाङ्गमशेषलोककिरीटनीराजितपादपद्मम् शनिरुवाच यत्पादपङ्कजरजपरमादरेण संसेवितं सकलकल्मषराशिनाशम् कल्याणकारणमशेषनिजागुणानां सत्वं नृसिंहमयि देहि कृपावलोकम्। सर्वत्र चञ्चलतया स्थितयापि लक्ष्म्या ब्रह्मादिवन्द्यपदया स्थिरया न्यसेवी। पादारविन्दयुगलं परमादरेण सत्वं नृसिंहमयि देहि कृपावलोकम्। यद्रूपमागमशिरप्रतिपाद्यमाद्यम् आध्यात्मिकादिपरितापहरं विचिन्त्यम् योगीश्वरैरपगताखिलदोषसङ्घैः सत्वं नृसिंहमयि देहि कृपावलोकम्। प्रह्लादभक्तवचसा हरिराविरासस्तम्भे हिरण्यकशिपुं यउदारभावः। ऊर्वोर्निधाय तदुरो नखरैर्ददार सत्वं नृसिंहमयि देहि कृपावलोकम्। यो नैजभक्तमनलाम्बुधिबूधरोग्र भङ्गप्रघातविशदन्ति सरीसृपेभ्यः सर्वात्मकः परमकारुणिकोररक्ष सत्वं नृसिंहमयि देहि कृपावलोकम्। यन्निर्विकारपररूपविचिन्तनेन योगीश्वराविषयवीत समस्तरागाः विश्रान्तिमापुरविनाशवतीं पराख्यां सत्वं नृसिंहमयि देहि कृपावलोकम्। यद्रूपमुग्रमरिमर्दनभावशालि सञ्चिन्तनेन सकलाघविनाशकारी भूतज्वरग्रहसमुद्भवभीतिनाश सत्वं नृसिंहमयि देहि कृपावलोकम्। यस्योत्तमं यश उमापतिपद्मजन्म शक्रादिदैवतसभासु समस्तगीतम् शक्त्यैव सर्वशमलप्रशमैकदक्षम् सत्वं नृसिंहमयि देहि कृपावलोकम्। श्रीकृष्ण उवाच एवं श्रुत्वा स्तुतिं देवः शनिना कल्पितां हरिः उवाच ब्रह्मवृन्दस्थं शनिं सद्भक्तवत्सलम्। नरसिंह उवाच प्रसन्नोऽहं शनेतुभ्यं वरं वरयशोभनं यं वाञ्छसि तमेव त्वं सर्वलोकहितावहम्। शनिरुवाच नरसिंह त्वं मयि कृपां कुरु देवदयानिधे मद्वासरस्तव प्रीतिकरस्याद्देवतापते।
मत्कृतं त्वत्परं स्तोत्रं शृण्वन्ति च पठन्ति च सर्वान् कामान् पूरयतां त्वं तेषां लोकभावना। नरसिंह उवाच तथैवास्तु शनेऽहं वै रक्षो भुवनमास्थितः भक्तकामान् पूरयिष्ये त्वं ममैकं वच शृणु। त्वत्कृतं मत्परं स्तोत्रं यः पठेत् शृणुयाच्च यः 12 त्वद्भयं मास्तु तस्य वै। शनिर्नरहरिं देवं तथेति प्रत्युवाचः ततः परमसन्तुष्टाः जयेति मुनयो वदन्। इत्थं शनैश्चरस्याथ नृसिंहदेव संवादमेतत्स्तवनं च मानवः शृणोति यः श्रावयते च भक्त्या सर्वाण्यभीष्टानि च विन्दते ध्रुवम्। इति शनैश्चरकृत नरसिंहस्तुतिः।